ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः।
ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः।
ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः।
ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः।
ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्
ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्।
ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम्।
ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्।
ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम्।
ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीह्वां पूर्णचन्द्रनिभाननाम्। ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं
चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजीवां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं
चतुर्भुजां ललजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां लालजिह्वां पूर्णचन्द्रनिभाननाम् ॐ क्रीं क्रीं कालिके नमः। ॐ